निशम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मुं न्यूनां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वास भीमार्जुनसमायुधि युयुधानो विराटस्य द्रुपदस्य महारथा वृषकेतुस्य गितानः काशीराजस्य वीर्यवान् पुरजित्कुन्तिभोजस्य शैब्यस्य नरपुङ्गवः युधामन्यस्य विक्रान्त उत्तमौजास्य वीर्यवान् सौभद्रो द्रौपदेयस्य सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि भोजद्विजोत्तमा नायका मम सैन्यस्य सन्याद्यन्तां प्रदीपिते भवान् भीष्मस्य कर्णस्य कृपस्य शमितिञ्जयः अश्वत्थामाभिकर्णस्य सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदत्ते च जीविका नानाशस्त्रप्रहरणा सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्रिदमेतेषां बलं भीमाभिरक्षितं कर्मेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन्नाशं कुरुवृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मो प्रतापवान् ततः सैन्यस्य वीर्यस्य रणवानकगोमुखाः सहसैवाग्रहण्यन्त ससर्गस्तु मनो भवतु ततः श्वेते हरियुक्ते मातिस्यन्दने स्थितौ माधवः पाण्डवश्चैव विमर्शन्तौ प्रदत्मकुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मारुकोदरः अनन्तवीर्यं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलसहदेवस्य सदोषमणिपुष्पकौ काश्यपस्य परमेश्वरः सिंहग्नि च महारथः धृष्टद्युम्नो विराटस्य सात्यकिश्च पराजितः द्रुपदो द्रौपदेयश्च सर्वशः पृथिवीपते सौभद्रस्य महाबाहु शैकान्तद्मो पृथक् सघोषो धार्तराष्ट्राणां हृदयानि प्रजायेत् नभस्य पृथ्वीं चैव तुमलो व्यनुनादयन् अतः व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिन्दवान् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिन्दवान् धार्तराष्ट्रान् कपिध्वजः ఒకసారి అథ వ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజః ఇదే గర్మాట మనం గుర్తుపెట్టుకోవాల్సింది ఎక్కడ స్వభావంతో వెరీ గుడ్ చెప్పు ప్రవృత్తే శస్త్ర సంపాతే తదుద్యమ్య పాండవః ఋషికేశం తథా వాక్యం ఇదమహీమతే అర్జున ఉవాచ సేనయోరుభయోర్मध्ये రథం స్థాపయామ్యచ్యుతా యావదేకాభిరిక్షేమం योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानपेक्षेऽहं ययेतेऽत्र समागताः నమస్కారం చేస్తూ ఉండండి चिकीर्षवा संजय उवाच एवमुक्तो ऋषिकेशो सेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महिषिताम् उवाच पार्थ पश्येतात्
पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् सखा श्वशुरान् सुहृदस्यैव श्रेणयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परया विष्णो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेवं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुस्य शरीरे मे చెప్పండి. रोमहर्षस्य जायते गाण्डीवं संसदे हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काञ्चे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काञ्चितं नो राज्यं भोगसुखानि च कर्मेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्य पितरं पुत्र सदैव च पितामहः मातुला श्वशुरा पौत्रा शाला सम्बन्धिनस्तदा एतान्नहं तु पृच्छामि ततोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किन्नु मयि कृते निहत्य दातराष्ट्रान् का प्रीतिः स्यात् जनार्दन पापमेवाश्रये तस्मात् हत्वैतानाथतायिनः तस्मान्नर्हा वयं हन्तुं दातराष्ट्रान् स्वबान्धवान्. Very good. स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोकोपहत चेतसः क्ले कृतं दोषं कुलक्षये कृतं दोषं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षये कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति लोभोपहत चेतसः कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मे नष्टे कुलं कृष्णम् अधर्मो विभवत्युत अधर्मा विभवात् कृष्ण अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः Very good. स्त्रीषु दुष्टासु वास्तेया जायते वर्णशङ्करः शङ्करो नरकेयैव कुलघ्नानां कुलस्य च पतन्ति पितरो येषां उत्तपिण्डोदकस्त्रियः Very good. दोषे रेते कुलज्ञान कुलघ्नानां वर्णशङ्करकारकै उच्चादन्ते जातिधर्म कुलधर्म सनातन शाश्वताः कुलधर्मस्य शाश्वत उत्पन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रम अहो बत महत्पापं कर्तुं व्यवसिता वयं यतिराजसुखलोभेन हन्तुं स्वजनमुद्यता यदि मम प्रतीकारं अशस्त्रशस्त्रपाणयः धातराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वा अर्जुनः शङ्के रथोपस्थौ पावसित् सुजस्य सशरं चापं शोकसंविघ्नमानसः. వెరీ గుడ్. ఒకసారి నీ పేరు ఏం చదువుతున్నామ్మా? 5వ క్లాస్ చదువుతున్నాడు. ఎవరు వస్తున్నాడు? గురు కిరణ్. 47 శ్లోకాలు ఈ వాటికి కరెక్ట్గా నెల రేపటికి అవుతుంది. 28వ తారీఖు రేపు మనం ప్రారంభించి ఈ నెలలలో చాలా అద్భుతంగా చెప్తున్నాడు. అతను పాపం ఓపిక తక్కువ, సరిగ్గా శ్లోకం ఊపిరికి అందట్లేదు కానీ శ్లోకాలన్నీ వచ్చు. ఇది పొట్ట కాదు, ఇది శ్లోకాల పుట్ట
కాబట్టి చాలా చక్కగా మీరందరూ కూడా చూసారా, 1వ అధ్యాయం అంతా అప్పచెప్పేశాడు. ఇలా ఈ 1వ అధ్యాయంలో ఎన్ని శ్లోకముల వరకు అప్పచెప్పగలిగితే అది నాకు ఇక్కడికి వచ్చి చెప్పచ్చు.